श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। सरस्वती स्वादु तदर्थवस्तु निष्यन्दमाना महतां कवीनाम् अलोकसामान्यमभिव्यनक्ति परिस्फुरन्तं प्रतिभाविशेषम्। अस्याः कारिकायाः विषये केचन विषयाः अस्माभिः पूर्वस्मिन् पाठे दृष्टाः। इदानीं किञ्चित् विशेषविवरणं पश्यामः। वस्तुमात्रम् अलङ्काराः रसादयश्चेति त्रिषु ध्वनिप्रभेदेषु अन्तिमः रसादिः एव वस्तुतः काव्यस्य आत्मा भवति। वस्त्वलङ्कारध्वनिः तु रसं प्रति पर्यवस्येते। अयञ्च अर्थः इतिहासमुखेन समर्थितः आनन्दवर्धनाचार्येण। आदिकाव्ये रामायणे मा निषादप्रतिष्ठां त्वमगमः इत्यादि प्रसिद्धे श्लोके आदिकवेः क्रौञ्चद्वन्द्ववियोगोत्थः करुणस्थायी भावात्मकः शोक एव प्रकाशते। असौ शोक एव अनेन कविना श्लोकरूपेण परिणतः अस्ति। नाम सः कविः श्लोकरूपेण तत् परिणतवान्। शोकोऽयं प्रतीयमान एव, न तु वाच्यरूपः। एवं प्रतीयमानः अयमर्थ एव काव्यस्य आत्मा भवति इति आनन्दवर्धनः इतिहासमुखेन पूर्वस्यां कारिकायां सोऽर्थः अर्थात् काव्यस्यात्मा स एवार्थः तथा चादिकवेः पुरा इत्यस्यां कारिकायां सः प्रमाणितवान्। प्रतीयमानार्थ एव काव्यस्यात्मा इत्यत्र केवलम् इतिहास एव प्रमाणम् इति नास्ति। सहृदयानाम् अनुभवोऽपि तत्र प्रमाणमस्ति। केवलेन इतिहासप्रमाणेन सहृदयहृदयेषु सन्तुष्टिः नैव भविष्यति। प्रत्यक्षम् अनुभूतस्य वस्तुनः प्रमाणतायां सन्देहलेशोऽपि न भवति। अतः आनन्दवर्धनाचार्यः प्रतीयमानार्थ एव काव्यस्यात्मा इति स्वसंवेदनसिद्धमपि अस्ति इति निरूपयति। एवम् आदिकवेः आद्यश्लोकोऽपि शोक एव भवति इत्युक्त्वा सर्वत्र काव्ये रस एव आत्मभूत इति तस्यां ध्वनिकारिकायां प्रतिपाद्य सरस्वती स्वादु तदर्थवस्तु इत्यस्यां कारिकायां प्रतीयमानार्थ एव काव्यात्मा भवति इति निरूपयति। स्वसंवित्सिद्धमपि भवति इति अस्यां कारिकायां प्रतिपादितमस्ति। महाकवीनां वाणी अत्यन्तं विशिष्टा वर्तते। सा च प्रतीयमानार्थं निष्यन्दमाना भवति। महाकविवाण्याः प्रतीयमानः अर्थः स्वयमेव निष्यन्दते इत्यर्थः। प्रतीयमानस्य अर्थस्य प्रकाशः महाकविवाणीनां स्वभावः भवति। अयं च प्रतीयमानः अर्थः रसादिरूप एव, न तु वस्त्वलङ्कारानपि। एवं रसादिरूपं काव्यात्मानं निष्यन्दमाना महाकवीनां सरस्वती तेषाम् अलोकसामान्यं परिस्फुरन्तं प्रतिभाविशेषम् अभिव्यनक्ति। अत्र सरस्वती इत्यस्य तन्नाम्नी पुराणप्रसिद्धा नदी इत्यपि अर्थः वक्तुं शक्यते। सरस्वती नदी अन्तर्वाहिनी भवति। कविवाणी अपि काव्यात्मरूपस्य अर्थस्य अन्तर्वाहिनी वर्तते।
काव्यात्मरूपम् अर्थं निश्यन्दमाना महाकवीनां वाणी नाम काव्यं कवेः अलोकसामान्यं प्रतिभाविशेषं परिस्फुरन्तम् अभिव्यनक्ति। लौकिक्याः वाण्याः कविवाणी नितरां भिन्ना अलौकिकी च भवति इत्यर्थः। एतादृशम् अलौकिकत्वं यदि कविवाणीषु न दृश्यते तर्हि तत् काव्यम् आदरास्पदं न भवति इति आनन्दवर्धनाचार्यस्य सिद्धान्तः। लोकेऽस्मिन् काव्यप्रपञ्चम् अतिविस्तृतमपि द्वित्राः पञ्चशा वा महाकवयः इति अत एव उच्यते। सर्वेपि महाकवयः इति न उच्यते, केचन एव कालिदासमहाकविः, बाणमहाकविः, भासमहाकविः एवमित्यादि रीत्या केचन एव महाकवयः परिगण्यन्ते। यतोहि अस्मिन् ध्वनिमार्गे ते गतवन्तः इति कारणात्। काव्यात्मभूतेन प्रतीयमानार्थेन युक्तां कवेः वाणीं दृष्ट्वा सहृदयाः चिन्तयन्ति अयं कविः प्रतिभावान् अस्ति इति। काव्यं पठित्वा एव सहृदयाः कवेः अपूर्ववस्तुनिर्माणक्षमां प्रतिभां प्रत्यभिजानन्ति। महाकाव्येषु कवेः प्रतिभा परिस्फुरति इति अस्य तात्पर्यम्। यथा सरस्वती नदी आत्मत्वापादकं जलम् अन्तर्वहति, बहिः न दृश्यते, तथैव कवेः सरस्वती अपि काव्यात्मभूतं प्रतीयमानमर्थम् अन्तर्वहति। इयं च सरस्वती कवेः अलोकसामान्यं परिस्फुरन्तं प्रतिभाविशेषम् अभिव्यनक्ति। सहृदयः स्वयम् अनुभवति इयं वाणी प्रतिभावतः कवेः भवति इति। काव्यात्मरूपः प्रतीयमानार्थः प्रतिभां विना कवेर्मुखात् नैव निस्सरति। प्रतीयमानस्य अर्थस्य प्रतीतिः सहृदयस्य भवति चेत् अयं कविः प्रतिभावान् इत्यत्र नास्ति सन्देहः इति अत्र तात्पर्यं ज्ञेयम्। आचार्यः आनन्दवर्धनः महाकवीनां वाची बद्धादरः वर्तते। यतोहि सा वाणी प्रतीयमानार्थं प्रसूते। इयं वाग्धेनुः या सहृदयान् परिकल्प्य दिव्यान् रसान् पाययति वत्सान् गौः इव। गौः यथा वत्सान् पाययति तथा। अत एव भट्टनायकेन एवमुक्तं वाग्धेनुर्दुग्ध एतं हि रसं यद् बालतृष्णया तेन नास्य समः स्यात् दुह्यते योगिभिर्हि यः। सहृदयाः काव्यरसम् आस्वादयन्ति। उत्तमकाव्यरसास्वादनेन कवयितुः प्रतिभाविशेषोऽपि परिज्ञायते। काव्यस्य सः पन्थाः विज्ञायते येन संचरता परिस्नुते सरस्वती कमपि विशेषार्थरूपं रसम्। यच्च काव्यं यावदेव रसम् आस्वादयति तावदेव कवेः प्रतिभायाः भवति यशोलाभः। सा एव अभिव्यक्तिः महाकवित्वगणनायां कारणीभूता भवति। यथा वाल्मीकि, व्यास, कालिदासप्रभृतयः द्वित्राः एव महाकवयः इति परिगणिताः। एवं प्रतिभाविशेषस्य अलोकसामान्यम् इति विशेषणं दत्वा
महाकवीनां वाग्देवता अर्थतत्त्वरूपं प्रतीयमानं रसं निष्यन्दमाना सती अलौकिकीं नवनवोन्मेषशालिनीं प्रतिभां प्रमाणयति इति आनन्दवर्धनः साधितवान्। लोकेन सामान्यं यद्वर्णनं तत्तु न तथा चमत्कारोत्पादकं, यथा प्रतिभाविशेषेण अलौकिकं चमत्कारशाली वस्तुतत्त्वं वर्ण्यमानस्सन् चमत्कारसारतां प्रकटयति। एवम् अलोकसामान्यम् इत्यस्य अलौकिकः अर्थः। प्रतिभाविशेषमित्यस्य अर्थः वर्तते नवनवोन्मेषशालिनी बुद्धिः, या सामान्यप्रतिभायाः अतिरिक्ता विशिष्टा च भवति। एवम् अस्यां कारिकायां कविप्रतिभासम्बद्धान् बहून् विषयान् आनन्दवर्धनाचार्यः अनन्यसाधारणतया प्रतिपादितवान्।